इस मंत्र का जाप करने या सुनने से हमारे जीवन में जितने भी बाधा दुख परेशानियां हैं उनका नाश होता है और बड़े से बड़े महामारी हमें छू भी नहीं पाती है। तो आइए सुनते हैं सर्व बाधा निवारण मंत्र। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्। सर्व बाधा प्रशमनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव
सर्वदर्शनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव तया कार्यम् अस्मद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव तया कार्यम् अस्मद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी
ईश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य
ईश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम् सर्वबाधा प्रश्मनम् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अश्वद्वैरी विनाशनम्